तृतीयस्कन्धः अथ प्रथमोऽध्यायः। श्रीशुक उवाच एवमेतत्पुरा पृष्टो मैत्रेयो भगवान् किल क्षत्रावनं प्रविष्टेन त्यक्त्वा स्वगृहं वृद्धिमत् यद्वायं मन्त्रकृद्वो भगवान् अखिलेश्वरः पौरवेन्द्रगृहं हित्वा प्रविवेशात्मसात्कृतम्। राजोवाच कुत्र क्षत्तुर्भगवता मैत्रेयेण ससङ्गमः कदा वा सह संवाद एतद्वर्णयनः प्रभो न ह्यल्पार्तोदयस्तस्य विदुरस्यामलात्मनः तस्मिन् वरीयसि प्रश्नः साधुवादोपबृंहितः। सूत उवाच स एवं ऋषिवर्योऽयं पृष्टो राज्ञा परीक्षिता प्रत्याहतं सुबहुवित् प्रीतात्मा श्रूयतामिति। श्रीशुक उवाच यदा तु राजा स्वसुतान् साधून् पुष्णन् अधर्मेण विनष्टदृष्टिः भ्रातुर्यविष्टस्य सुतान् विबन्धून् प्रवेश्य लाक्षाभवने ददाह। यदा सभायां कुरु देवदेव्याः केशाभिमर्शं सुतकर्मगर्ह्यं न वारयामास नृपस्नुषायाः स्वाश्रैर्हरन्त्याः कुचकुङ्कुमानि द्यूते त्वधर्मेण जितस्य साधोः सत्यावलम्बस्य वनागतस्य न याचतो दातु समयेन दायम् तमोजुषाणो यदजातशत्रोः। यदा च पार्थप्रहितः सभायां जगद्गुरुः यानि जगाद कृष्णः न तानि पुंसाम् अमृतायनानि राजोरुमेने क्षतपुण्यलेशः। यदोपहूतो भवनं प्रविष्टो मन्त्राय पृष्टः किल पूर्वजेन अताह तन्मन्त्रदृशां वरीयान् यन्मन्त्रिणो वैदुरिकं वदन्ति अजातशत्रोः प्रतियच्छदायं तितिक्षतो दुर्विषहं तवागः सहानुजो यत्र वृकोदराहिः श्वसन् वृषा यत्त्वमलं बिभेषि पार्तांस्तु देवो भगवान् मुकुन्दो गृहीतवान् सक्षितिदेवदेवः आस्ते स्वपुर्यां यदुदेवदेवो विनिर्जिताशेष नृदेवदेवः स एष दोषः पुरुषद्विडास्ते गृहान् प्रविष्टो यमपत्यमत्या पुष्णासि कृष्णाद्विमुखो गतश्रीः त्यजाश्वशैवं कुलकौशलाय इत्यूचिवांस्तत्र सुयोधनेन प्रवृद्धकोपस्फुरिताधरेण असत्कृतः सत्स्पृहणीयशीलः क्षत्ता सकर्णानुजसौबलेन कयेन मत्रोपजुहावजिह्वम् दास्याः सुतं यद्बलिनैव पुष्टः तस्मिन् प्रदीपः परकृत्यास्ते निर्वास्यताम् आशुपुराश्वसानः स इत्थम् अत्युल्बणकर्णबाणैः भ्रातुः पुरो मर्मसुताडितोऽपि स्वयं धनुर्द्वारि निधाय मायाम् गतव्यथो यात् उरुमानयानः स निर्गतः कौरवपुण्यलब्धो गजाह्वयात् तीर्थपदः पदानि अन्वाक्रमत्पुण्यचिकीर्षयोर्व्याम् स्वधिष्ठितो यानि सहस्रमूर्तिः
पुरेषु पुण्योपवनाद्रिकुञ्जेषु अपङ्कतो येषु सरित्सरस्सु अनन्तलिङ्गैः समलङ्कृतेषु चचारतीर्थायतनेषु अनन्यः गाम् पर्यटन् मेध्यविविक्तवृत्तिः सदा प्लुतोऽधशयनोऽवधूतः अलक्षितस्वैरवधूतवेषो व्रतानि चेरे हरितोषणानि इत्थम् व्रजन् भारतमेव वर्षम् कालेन यावद्गतवान् प्रभासम् तावच्छशासक्षितिमेकचक्राम् एकातपत्राम् अजितेन पार्थः तत्राथ शुश्राव सुहृद्विनष्टिम् वनम् यथा वेणुजवह्निसंश्रयम् संस्पर्धया दग्धम् अथानुशोचन् सरस्वतीम् प्रत्यगियाय तूष्णीम् तस्याम् तृतस्योशनसो मनोश्च पृतोरताग्नेरसितस्य वायोः तीर्थम् सुदासस्य गवाङ्गुहस्य यच्छ्राद्धदेवस्य सासिषेवे अन्यानि चेह द्विजदेवदेवैः कृतानि नानायतनानि विष्णोः प्रत्यङ्गमुक्त्याङ्कितमन्दिराणि यद्दर्शनात् कृष्णम् अनुस्मरन्ति ततस्त्वतिव्रज्य सुराष्ट्रम् वृद्धम् सौवीरमत्स्यान् कुरुजाङ्गलांश्च कालेन तावद्यमुनामुपेत्य तत्रोद्धवम् भागवतम् ददर्श स वासुदेवानुचरम् प्रशान्तम् बृहस्पतेः प्राक्तनयम् प्रतीतम् आलिङ्ग्यगाढम् प्रणयेन भद्रम् स्वानामपृच्छत् भगवत्प्रजानाम् कच्चित् पुराणौ पुरुषौ स्वनाभ्य पाद्मानुवृत्तेह किलावतीर्णौ आसात उर्व्याः कुशलम् विधाय कृतक्षणौ कुशलम् शूरगेः कच्चित् कुरूणाम् परमः सुहृन्नो भामस्यास्ते सुखमङ्गशौरिः यो वै स्वसॄणाम् पितृवद्ददाति वरान् वदान्यो वरतर्पणेन कच्चिद्वरूताधिपतिर्यदूनाम् प्रद्युम्नास्ते सुखमङ्गवीरः यम् रुक्मिणी भगवतोऽभिलेभे आराध्य विप्रान् स्मरमादिसर्गे कच्चित् सुखम् सात्वत वृष्णिभोज दाशार्हकाणाम् अधिपस्सास्ते यम् अभ्यषिञ्चत् शतपत्रनेत्रो नृपासनाशाम् परिहृत्य दूरात् कच्चिद् हरेः सौम्यसुतः सदृक्ष आस्ते ग्रणीरथिनाम् साधु साम्बः असूतयम् जाम्बवती व्रताढ्या देवम् गुहम् योऽम्बिकया धृतोऽग्रे क्षेमम् स कच्चित् युयुधानास्ते यः फाल्गुनात् लब्धधनुरहस्यः लेभेञ्जसाधोक्षजसेवयैव गतिम् तदीयाम् यतिभिर्दुरापाम् कच्चिद्बुधः स्वस्त्यनमीव आस्ते श्वपल्कपुत्रो भगवत्प्रपन्नः यः कृष्णपादाङ्कितमार्गपांसुषु अचेष्टत प्रेम विभिन्नदैर्यः कच्चित् शिवम् देवकभोजपुत्र्या विष्णुप्रजाया इव देवमातुः या वै स्वगर्भेण दधार देवम् त्रयीयता यज्ञविधानमर्थम् अपि स्विदास्ते भगवान् सुखम् वो यः सात्वताम् कामदुगो निरुद्धः यमामनन्ति स्मः शब्दयोनिम् मनोमयम् सत्त्वतुरीयतत्त्वम् अपि स्विदन्ये च निजात्मदैवम् अनन्यवृत्त्या समनुव्रता ये
हृदीकसत्यात्मज चारुदेष्ण गदादयः स्वस्ति चरन्ति सौम्य अपि स्वदोर्व्याम् विजयाच्युताभ्याम् धर्मेण धर्मः परिपाति सेतुम् दुर्योधनोऽतप्यत यत्सभायाम् साम्राज्यलक्ष्म्या विजयानुवृत्त्या किं वा कृताघेष्वगमत्यमर्षि भीमो हि वद्दीर्घतमम् व्यमुञ्चत् यस्याङ्घ्रिपातम् रणभूर्णसेः मार्गम् गदायाश्चरतो विचित्रम् कच्चित् यशोधारथयूतपानाम् गाण्डीवधन्वोपरतारिरास्ते अलक्षितो यच्छरकूटगूढो मायाकिरातो गिरिशस्तुतोष यमौ उतस्वित्तनयौ पृथायाः पार्थैर्वृतौ पक्ष्मभिरक्षिणीव रेमात उद्दाय मृधे स्वरिक्तम् परात्सुपर्णाविव वज्रिवक्त्रात् अहो पृथापि ध्रियतेर्भकार्ते राजर्षिवर्येण विनापि तेन यस्त्वेकवीरोऽधिरतो विजिज्ञे धनुर्द्वितीयः ककुभश्चतस्रः सौम्यानुशोचेतमदः पतन्तम् भ्रात्रे परेताय विदुद्रुहेयः निर्यापितो येन सुहृत्स्वपुर्या अहम् स्वपुत्रान् समनुव्रतेन सोऽहम् हरेर्मर्त्यविडम्बनेन दृशो नृणाम् चालयतो विधातुः नान्योपलक्ष्यः पदवीम् प्रसादात् चरामि पश्यन् गतविस्मयोऽत्र नूनम् नृपाणाम् त्रिमदोत्पथानाम् महीम् मुहुश्चालयताम् जमूभिः वधात् प्रपन्नार्तिजिहीर्षयेषोऽपि उपैक्षतागम् भगवान् कुरूणाम् अजस्य जन्मोत्पथनाशनाय कर्माण्यकर्तुः ग्रहणाय पुंसाम् नन्वन्यथा कोऽर्हति देहयोगम् परो गुणानाम् उत कर्मतन्त्रम् तस्य प्रपन्नाखिल लोकपानाम् अवस्थितानाम् अनुशासने स्वे अर्ताय जातस्य यदुष्वजस्य वार्ताम् सखे कीर्तय तीर्थकीर्तेः इति श्रीमद्भागवते महापुराणे पारमहंस्याम् संहितायाम् तृतीयस्कन्धे प्रथमोऽध्यायः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। सद्गुरुनाथ महाराज की जय।